भद्रं कर्णेभिः शृणीयाम देवाः भद्रं पश्यमाक्षभिर्यजत्राः स्थिरैरग्निस्तुष्टो आगं स्वस्तनूभिः व्यसेम देवहितं युधायुः स्वस्ति नो इन्द्रः रुद्रश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्योरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओं शान्तिः शान्तिः शान्तिः। ओं भद्रं कर्णेभिः शृणीयाम देवाः भद्रं पश्यमाक्षभिर्यजत्राः स्थिरैरग्निस्तुष्टवागं स्वस्तिनोभिः व्यसेम देवहितं युधायुः स्वस्ति न इन्द्रो वृत्रश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्योरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु अपामां मापापमः सर्वास्मादध्नात्तिदोमुताः अग्निर्वायुश्च सूर्यश्च सह सञ्चस्करार्धिय वाव्यस्य रश्मिपतयः मरीच्यात्मानो अद्रुह वाव्यस्व रश्मिपतयः मरीच्यात्मानो अद्रुह देविर्भुवन सोपरिः पुत्रवत्वाय मे सुतः महन्नाम्निर्महामानः महासोमः सस्यः देवे पर्जन्योसोवरिः पुत्रवत्वाय मे सुतः आपाश्नोहिष्णेमावारक्षः अपास्मष्टिमपारगम् अपाघ्रामाप चावर्तिम् अपयर्धे वीरितो हित वज्रं देवे रजिताच्छ भुवनं देवसूहर्हि आदित्यानाधिततं देवीं योनिनोर्ध्वामुदिशितः शिवानस्यां तमस्ध्वन्तु दिव्या आपभोषदः सुम्रडीका सरस्वती माते व्योमसन्ध्रसे स्मृतिः प्रत्यक्षमयति ह्यम् अनुमानच्छत्यचतुष्टयम् एतेरादित्यमण्डलं सर्वैरेव विद्यास्यते सूर्यो मरीचि मादत्ते सर्वस्माद्भुवनादधि तस्याः पाकविशेषण स्मृतं कालविशेषणम् इन्द्रं न देव प्रभावात्मा वाक्काचित् अक्षयस्वध्वन्दते यथान्तं तान्नजो विसमायन्ते पौर्सोर्सते न निवर्तते एवं न समुत्थान काला संवत्सरश्रिताः अणुसच्च महासच्च सर्वे समवयन्त्रितं सते वर्चे सर्वेष्वमाविष्टः ऊरुस्सन्न निवर्तते अधिसंवत्सरं विद्यातु तद्धेव लक्ष्मणेत् अणुभिश्च महद्भिश्च समारूढः प्रदृश्यते संवत्सरः प्रत्यक्षेण नाधिसत्त्वः प्रदृश्यते कठोरो विक्लितः पिङ्गः एतद्धरुलक्षणं यत्रे तद्धु प्रदृश्यते सहस्रं तत्र नीयते एक हि शिरो नानोमुखे कृतं तद्धृतलक्षणम् उभयतस्य पेन्द्रियाणि जल्पितं त्येव दिहते शुक्लकृष्णे संवत्सरस्य दक्षिणवामयोः पार्श्वयो तस्मैषाः भवति शुक्रं ते अन्यध्यजतं तेनन्यत विषुरूप्याः निध्योरिवासी विश्वाहि मायावसि स्वदावः भद्रा ते पूषान्यः रातिरस्विति नात्र भुवनं न पूषा न पशवः नादित्यसंवत्सर एव प्रयक्षेण प्रियतं विद्यातो एतद्वै संवत्सरस्य प्रियतं रूपं योऽस्य महानर्ध उत्तत्समानो भवते इदं पुण्यं कुरिष्येते तमाहरणं दध्यातो साकं ध्यान सप्तधमाहुरेकजं षड्द्वया ऋषयो देवजायते तेषामिष्टानि विहितानि तामस्याः स्तात्रे रेजन्ते विकृतानि रूपाशाः को नो मर्यामध्यतः सखायमब्रवीत यः को आस्मा दीशते स्थिध्या च सखिविद सखायां न तस्य वाचभः भागो अस्ति यदि शृणोत्यलका शृणोते न हि प्रवेधः सुक्रतस्य बन्धामिते ऋतुर्प्रणनुध्यमानः विननाधाभिधावः षष्टिश्च त्रिशकावल्गाः शुक्लकृष्णौ च षष्टिकौसाराघवस्न्येर्धरश्च दक्ष वसन्तो वसुभिः सृह सह संवत्सरस्य सवितोः प्रैषा कृतध्वा स्मृतः अमूनाधायत एत्यनान् अमुच्या परिरक्षतः एता वाचाः प्रयज्यन्ते यत्रे तधूप दृश्यते एतदेव विजानीयातो प्रमाणं कालपर्यये विशेषणं तो वक्ष्यामः ऋतूनां तन्निबोधत शुक्लभासा रुद्रगणः ग्रीष्मेण वर्तते सः निजहान् पृथ्वी सर्वां ज्योतिषा प्रतिख्येनः सः विश्वरूपाणि भासासि आदित्यानां निबोधत संवत्सरेणं कर्मफलं वर्षाभिर्दतता सः अधुगोः दुःखचक्षुरिव तद्धापीत इव दृश्यते शीतेन व्यधयन्नि
वरुदक्ष इव दृश्यते हृदयते ज्वलतच्छैव श्याम्यतच्छाच्छ चक्षुषि या वै प्रजा भ्रस्यन्ते संवत्सरात् भ्रस्यन्ते याः प्रतितिष्ठन्ति संवत्सरे ताः प्रतितिष्ठन्ति वर्षाभ्य इत्यर्थः दुःखोति तस्यैव विप्रसन्ने कनीनिके आङ्ख्ये चात्क्षणं नास्ति बभूनां तन्निबोधते कनकाभानि वासासि आहतानि निबोधत अन्नमस्नीत मृज्मेत अहं वोजो वनप्रदः एता वाचः प्रयुज्यन्ते शरद्योत्र प्रदृश्यते अभिधून्वन्तो विघ्नस्थित वातवन्तो मरुद्गणः अमुतो ज्योतिमिषो मुखामिहेम्यव सन्नद्धास्सः ददृशेः अपध्वास्तैर्यस्ति वर्णैरिव विशिकासः कपर्दिनः अकृतस्य योत्स्यामानस्य क्रुद्धस्यैव लोहिनी हेमतच्चक्षुक्षीषि विद्यातु अक्षयोः क्षिपणेरिना दुर्भिक्षं देवलोकेषु मनुना मधुकं गृहे एता वाचः प्रवदन्ति वैद्युतो यान्ति शैशिरीः ता अग्निः पवमान अन्ये अन्वेक्षत इह जीविकाम परिवपश्यन् अस्तस्येष्य भवति हवस्य तपसः मरुतसूर्यः त्वच्चः शर्मसप्रधा आवृणे अतिताम्राणि पवासासि अष्टवज्रशतग्नि च विश्वदेवा विप्रहरन्ति अग्निजिह्वा असच्छत नैव देवो न मर्त्यं न राजा वरुणो विभुः नाग्निर्नेन्द्रो न पवमानः मातृकृच्छन्न विद्यते जीवस्मैकः धनुरात्निः पृथिव्यामपराश्रितः तस्येन्द्रो वम्रिरूपेण धनुर्ध्यानमद्वयं तदिन्द्र धनुरित्यध्यम् अभ्रवर्णेषु चक्षसे एतदेव संयोर्भार्भस्य इत्यस्य एतद्रुद्रस्य धनुः रुद्रस्य त्वेव धनुरार्ध्निः शिरः उत्पेशव सा प्रवर्गो भवतु तस्माद्ध्यास्तव प्रवर्घ्येण यज्ञेन यजते रुद्रस्य सा शिरः प्रसीददाति नैन रुद्रो अरुको भवति या एवं वेद अत्योर्धक्षोतिरच्छातु शिशिरः प्रदृश्यते नैव रूपं न वासासी न चक्षुः प्रतिदृश्यते अन्योन्यं तु न हिस्रातः सदस्तदैव लक्षणम् अबोहिताक्षे शारसीर्निशे सूर्यस्योदयनं प्रति त्वं कर्षिण्यसञ्जुलिकं त्वं करोषि निजानुकाम्यानाञ्जलिका अमीवाचमुपासतामित तस्मै सर्वऋतवो नमस्ते मर्यादा करत्वात्पुरोधां ब्राह्मण आप्नोति यं यो यं वेद स खलु संवत्सर एतैस्मानाभिनिभ सह इंद्राय सर्वाङ्कमानाभिवहति स तृप्सः तस्यैषा भवति अवद्रश्नो अशुमतिमतिष्ठते यानः कृष्णो दशविसहस्रैः अवर्तमिन्द्रः शिच्छाधमन्तम् उपनुसहितं नृमाणामधद्धामिते यत एव इन्द्र सलावृक्तः सह असुरान् परिवृच्छते पृथिव्या सुमते तामन्वस्थितः संवत्सरो देवं च नैवं विदुषाचार्यन्तवासिनो अन्योन्यस्महे दृह्यतां यो दृह्यते भ्रस्यते स्वर्गाल्लोकात् इत्युष्णमण्डलानि सूर्यमण्डलान्याख्यायिकाः अतिवोर्ध्वासनिर्विशनाः आरोगाभ्राचः पटरः पतङ्गः सर्वस्वर्णरो ज्योतिषिमान् विभास ते अस्मै सर्वे देवमातपन्ते ऊर्जं दुहान अनुपस्सरन्त इति कश्यपोष्टमः स महामेरुं न जहते तस्यैष्याभतीयते शिल्पं कश्यप रोचनावतो इन्द्रियावत्वशुकलं चित्रभानुः यस्मिस्तूर्यः अर्पितास्थपः साकं तस्मिन् राजानमधिमि विश्रयेमतिम्यमिति ते अस्मै सर्वे कश्यपाघ्नवोदर्लभन्ते तास्योमः कश्यपादधि निर्धमन्ते भ्रष्टाकर्म कृतिवैवं प्राणो जीवानीन्द्रियजीवानि सप्तशीर्षाण्यः प्राण्याः सूर्या इत्याचार्याः अपश्यमामहमेतं सप्त सूर्यानि तेषां पञ्चकर्णो वात्सायनः सप्तकर्णच्च प्लाक्षिः अनुश्राविक एव नौ कश्यप
इति उभावधयते न हि केस्येकुं वा महामेरुं गन्तुम् अपश्य महामेत्सूर्यमण्डलं परिवर्तमेनं गार्यः प्राणत्रात्र गच्छन्त महामेरुम् एकं चाजहतं भ्राजपटपरग पतङ्गनिहाने तिषन्नातपन्ति तस्मादिह तृप्ते तप अमुत्रेततरे तस्मादिह तत्रे तपाः तेषामेषा भवति सप्तसूर्यादिवमनुप्रविष्टाः तानन्वेते पदिभिर्दक्षिणावान् ते अस्मै सर्वे घृतमातपन्ते ऊर्जं दुहान अनपस्वरन्ति इति सप्तर्षिजस्वर इत्याचार्याः तेषामेषा भवति सप्तदिशो नानासूर्याः सप्तहोतारा ऋत्विजः देव आदित्य ये सप्त तेभिः सोमाभिरक्षण इति तदप्यायम्नायः दिग्भ्राजा ऋतून् करोति एतयैव व्रत सहस्रसूर्यतया इति वैशम्पायनः तस्मैषा भवति यद्धाव्या इन्द्रते शतशतं भूमिः उत स्यो नत्वा वृद्धिन् सहस्रसूर्याः अनुनजातमष्ट रोदसीति नानालिङ्गत्वात् धृतानां नानासूर्यत्वम् अष्टौ तु व्यवसिता इति सूर्यमण्डलान्यष्टात ऊर्ध्वं तेषामेषा भवति चित्रं देवानामदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नो अप्रा ध्यावा पृथिवी अन्तरिक्षं सूर्या आत्मा जगतस्तुष्ट सक्षेति क्वेधमभ्रवन् विशेते क्वायं संवत्सरो मिदः क्वाह क्वेयं देव रात्रिक्वा मासा ऋतवः श्रिताः अर्धमासा मुहूर्ताः निमेषस्तुटेभिः सह क्वेमा अपो निविशन्ते यदितो यान्ति सम्प्रते कालातपस्सन्निवसन्ते अपसूर्ये समाहिताः अभ्राण्यपः प्रबध्यन्ते विद्युत्सूर्ये समाहिता अनवर्णे इमे भूमि इयं च शौचा रोदसे किस्विधत्रान्तर भूतं येनेम विधृते विभे विष्णुना विधृते भूमि इति वस्तस्य वेदना धेनुमति हितिः भूतं सूयवसने मनुष्ये दशस्य पृष्ठभ्राध्नो श्रोधसे भ्राध्रोदसे विष्णवे दाधर्धपृथिवीमभितो मयूकैः किन्तद्विष्णोर्बल माहुः का दीप्तिः किं परायणं योको यद्धारयद्देवः रेजते रोदसी उभे वाताद्विष्णोर्बला माहुः अक्षराद्दीप्ति च रुच्यते त्रिपदाद्धारयद्देवः यद्विष्णोरेकमुत्तमम् अग्नयो वायवच्छैव एतदस्य परायणं पृच्छामि त्वं परं मृत्युम् अवं मध्यमुं च तं लोकं च पुण्यपापानं एतत्त्वचामि सम्प्रति अमुमाहुः परं मृत्युं पवमानं तु मध्यमम् अग्निरेवावं मृत्युः चन्द्रमाच्छत रुच्यते अनाभोगाः परं मृत्युं पापाः संयन्ते सर्वदा अभोगस्त्वैव संयते यत्र पुण्याकृतो जनाः ततो मध्यमा मायन्ते चतुमग्निं च सम्प्रति पृच्छामि त्वा भावकृतः यत्र यातायते यमः त्वन्नः प्रब्रूहि यदि वैत्ता सतो ग्रहान् कस्य भादुते सूर्याः पापनिर्घन्ते सर्वदा रोदस्यन्तर्देषु तत्र नश्यन्ते वासवैः ते शरीराः प्रबध्यन्तो यथा पुण्यस्य कर्मणः आपाण्या पादकेशा च तत्र तेयो निजा जनाः मृत्वा पुनर्मृत्यो मापद्यन्त्याद्यमानस्य कर्मभिः अशातिकाः कृमया इव ततः पूयन्ते वासवैः अपैत्यं मृत्युजयन्ते या एवं वेद सा कल्वैवं विद्ब्राह्मण दीर्घश्रुतमो भवति कस्य स्यातिथि सिद्धगमनः तस्यैषा भवति आयुष्मिन्दः सपा वासवाः रोहन्ति पूर्वारुह ऋषिर्हा दीर्घश्रुत्तमः इन्द्रस्य घर्मो अतिध्यरिते कन्यकश्यपः पश्यको भवति यस्सर्वं परिपश्यतीति साक्ष्मात् अधाग्नेरष्टपुरुषस्य तस्यैषा भवति अग्नेनय सुभदः राये अस्मान् विश्वानि देवमयो वयुनानि विद्वान् सुयोध्यस्मजुषुहोराणमेनाः भूयिष्ठन्ते नम विक्तिं विधेमहे अग्निच्च जातवेदच्छ सहो जाजरा प्रभुः वैश्वानरोर्नर्यापाच्छ पंडिताराधाच्च सप्तमः विसर्पवेवाष्टमोऽग्नीनाम् एतिष्ठे वसवः
क्षिता इति यथर्वे वाग्नेरर्वे रक्षिर्विशेषः नीलार्चिच्छा पीतकार्चिच्छेति अथ वायुरेकादश पुरुषः स्मैकादश स्त्रीकस्य प्रभ्रजामा मानव्यवधाताः याच्च वासुके वैद्युताः रजताः परुषाः श्यामाः कपिलातिलोहिताः ऊर्ध अवपतञ्च पतन्ताच्च वैद्युत इत्येकादश नैनं वैद्युत ह्यनस्ते या एवं वेद सा होवाच वासः व्यासः पाराशर्यः विद्युद्धमेहमेवाहं मृत्युमेच्छमिति न तक्वा त्वकामहते या एवं वेद अधगन्धर्वगणाः स्वानभ्राटु अङ्घररिर्भारिः हस्तः वृषानुशिर्विश्वावसुः मूर्ध्वान्वंसुवहर्यक्ष कृतिर्चेकादश गन्धर्वगणाः देवाच महादेवाः रश्मयच्छा देवा गरगिरः नयनं गिरो हिनन्ति या एवं वेद गौरी ममाय सलिलानि तक्षते एकपदे द्विपदे सा चतुष्पदी अष्टापदे नवपदे बभूवसे सहस्राक्षर परमे व्योमन्निते वाचो विशेषणम् अध निगधा व्याख्यात तानुर्क्रमेष्य वराहवत्सत्तपनः तपसः विद्युन्मानः सोधोपयः स्वापयो गृहमेधाच्छे चेते ये चेमे सिमि विद्विष्यः सर्जन्याः सप्त पृथिवीमपि वर्षन्ते वृष्टिभिरिते एतवैव विभक्तिविपरीतः सप्तभिर्वातैरुधीरिताः अमूल्लोकानभिर्भिः वर्षन्ते तेषामेषा भवति समानमेतदुदकम् उच्छ्वैता वचाभिः भूमिं पर्जन्या जिन्वन्ति देवं जिन्वन्यग्नया इति यदक्षरं भूतकृतं विश्वे हे देवा उपासते महर्षिमस्तामस्य गोप्तारं यमदग्ने नमकुर्वत यमदग्निराप्यायते छन्दोभिच्चतुरुत्तरैः राजस्वमस्य तृप्तास्याः ब्राह्मणवीर्यावत शिवानः प्रदिशो दिशः तच्चं योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दविस्वस्तिरस्तु नः स्वस्तिर्मानुष्येभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदेशं चतुष्पदे सोमा वा असोमाप इति निगधा व्याख्याताः सहस्रभृदीयं भूमिः परं योपसहस्रावृत अश्विना भुज्युन्ना सत्या विश्वस्य जगतास्पते याया भूमिः पतिर्व्योम मिदुनन्तादुर्युधः पुत्रो बृहस्पति रुद्रः शर्मा इति स्त्रीपो पुममं शुक्रन् वामन्यध्वजं वामन्यतु विषुरूपे अहानि धौर्यवस्तः विश्वहीमाय अवदः स्वधावन्तो भद्रावं पूषणविहारतिस्तरस्तु वासाच्यो चित्रो जगते निधानोद्भवा भूमि चरदः सखायतावस्विना रासभ्यास्य हवं मे सुभस्पतेद आगतसूर्यासः चिग्रोह बुद्धिमस्यष्टनो दमेघः रयिच्छा रयन्न कच्छिन्मां आवाहः तमोहधर्नो भिरात्मास्वतिभिः अंतरिक्षपृथ्भिः रपोधकाभिः तिस्रः क्षप्रस्ति श्रीरः तीव्रजद्भिः नासत्या भज भुज्यमाहाधुङ्गतङ्गैः समुद्रस्य धन्वन्नार्धत्रस्यः पारे त्रिभिर्दैः सपतवद्भिः षडैस्वैः सवितारं वितन्वन्तम् अनुबन्धाति साम्बरः अपुभूषाम्भरश्चैव सवितारेपसो भवतो त्वं सुतृप्तं विधत्वैव बहु सोमागिरं वसे अन्वेति तुग्रो वक्रियान्तम् आयसूयन्तो स्वमतृषोः सा सर्षास्मस्तो मोदत्यो ततः वाचोगः पिपाति ततो स तद्घो विस्पात्येत्मने रक्षसाननित्योच्चाय ये अन्वेति परिवृत्ताः वृत्यास्तः एवं मेतास्तो अश्विन चायेते युः पृथ्व्योः अहरर्घ अर्भन्धदादे तयोरेतो वत्साह रोता हो रात्रे पृथिव्याः आहा दिवो रात्रिः ता विसृष्टो सुस्तोधम्पदे एव भवतः तया रेतो वत्सो अग्निच्छादित्य रात्रेर्वत्स्यः श्वेत आदित्याहोऽग्निः ताम्रो अरुणः
ताविसृष्टोः दम्पती एव भवतः तयोरेतोः वत्सोऽत्रच्च वैद्यच्चाग्निर्वत्रः वैद्युत आदित्यः सा ताविष्टसृष्टो दम्पती एवं भवतः तयोरेतो वत्सो उष्मा च नेहारच्च वृत्रस्योऽशाम वैद्युतस्य नेहारः तौ तावेव प्रतिबध्यते सेयुरात्रि गर्भिणी पुत्रेण संवसते तस्या वा एतद्दुल्भणं यद्रात्रौ रश्मयः यथा गोर्भर्भिण्या उल्भणम् एवमेतस्य उल्भणं प्रजेष्ठुः प्रिया च पशुभिश्च भवति या एवं वेद एतमुज्झन्तमाप्यं तं जेते आदित्यपुण्यस्य वत्सः अधः पवित्राराङ्गिरसः पवित्रवन्तः परिवाजमासते पितेषां प्रत्नो आभिरक्षति व्रतं महासमुद्रं वरुणस्थिरोधते धीरायिच्ये कुद्धरणेश्वराभं पवित्रं ते विततं ब्रह्मणस्पते प्रभुर्गात्राणि पर्देशे विश्वतः आतप्ततनूर्न तदामो अश्नुते श्रुताश इद्वहन्तः समास्यत ब्रह्मदेवानाम् असत्यसज्जे ततक्षु ऋषयः सप्तात्रिच्छ यत्सर्वं त्रयो अगस्त्य च नक्षत्रैः संकृतो वसन् अधः सवितुः स्यावास्यः वर्तिकामस्य अमीयार्क्षाः निहितास उच्छा नक्त्रं ददृशे श्रेः कुहो चिद्धिवेयोः अदब्धानि वरुणस्य व्रतानि विचाखसच्छन्द्रमा नक्षत्रमेते सत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् तत्सवितुर्वणीमहे वयं देवस्य भोजनं श्रेष्ठ सर्वधातमं गुरुं भगस्य धीमहि अपागहता सवितातृभिन् सर्वादिवो अम्दस्सः नक्तं तान्यभवं दृशे हस्तस्न सम्भविष्यामः नामैव नाम मे नपुसकं पवास्त्रस्य स्मे स्थावरो संयथ जङ्गमः यजोक्षये यजोयक्षे अष्टाहे च मया भूतान्यचक्षत पशवो मम भूतानि अनुभञ्जो स्मृहं विवः स्त्रियः सतिः तामुमे उषपुषाहुः पश्य दक्षिण्वान्न विचेतकदन्दाः कविर्यः पुत्रस्य यमाचिकेत यस्ता विजानत् सात्सवितुः पिता सत् अन्धो मणिविन्धत तमनङ्गुलिरावयत ग्रीवः प्रत्यमुञ्चतो तमजिह्वा असच्चत्त ऊर्ध्वमूला व्याख्याकं वृक्षं यो वेद सम्प्रति नासा जातो जनश्रद्धजात् मृत्युर्मा मार्यादितिः सहसितारुधितङ्गितं वीणा पणवलासितं प्रदं जीवं याच्छ यत्किञ्चितिम् अङ्गानि स्नेव विद्धि तत् आतृष्यः श्रुत्वस्य ध्यायत अस्माज्ञाता मे मिदो चरन् पुत्रो निरुत्या वैदेह आचेत यच्छेतनः सतं मणिविन्धंत सोऽनङ्गुलिरावयत सोऽग्रीवः प्रत्यमुञ्चतो सोऽजिह्वो असच्छत नैतं रसिं विदित्या नगरं प्रविश्रेत् यदि प्रविशेत् मिधौ चरित्वा प्रविशेत् तत्सम्भवस्यं व्रतम् आतमग्नेरथं तिष्ठः एकाश्वमेकयोजनम् एकचक्रमेकधुरं वातध्राजगितिं विभोन ऋष्यतेन व्यधते न्यास्योक्षो यातु सज्जते यश्रोतान् रोहिताच्छताच्छाग्ने रथे युक्त्वा तिष्ठते एकया च दशभिश्च स्वभूते द्वाभ्यामिष्टये विशत्या च तिस्रुभिश्च वहसे त्रिसिता च नियुद्भिर्वायुर्वायविहितां विमुञ्च अतानुष्य प्रतनुष्य उद्धमाधमा सन्धमा आदित्य चन्द्रवर्णानां गर्भमादेहि याः पुमान् इतसिक्ता सूर्यगतं चन्द्रमसे रसं कृधि वाराधञ्च दञ्झन्याघ्रेऽग्निं या योको रुद्र उच्यते असंख्यस्ता सहस्राणि स्मर्यते च न च दृश्यते एवमेतन्निबोधत अमन्ध्रेरिद्रहरिभिः या हि मयूरारोभिः मात्वा केचिन्नि योमरिन्नपासिनः ददन्वेव ताहि मामन्ध्रैरिन्द्रहरिभिः
यामि मयूररभोमभि मा केचिन्ये येमुरिन्नपासिनः निधन्वेवाताम् इमनुविच्छ महाद्भिच्छ निघृष्टैरसमायुतैः कालैर्हिरत्वमापन्नैः इन्द्रायाहि सहस्रायुको अग्निर्व्यभ्राष्टिवावसः वसनः वायुरश्वेतसिक्रुन्दः कः संवत्सरो विषुवर्णैः नित्यस्ते सुचरास्तव स्वभ्रमण्यो स्वब्रह्मण्योऽन्यम् इन्द्रागच्छ हरिव आगच्छ मेधातिथेः मेषवृषणस्वस्य मेने गौरवस्कन्धिन हल्यायै जारकौशिकब्राह्मण गौतबुभ्रूभावन अरुणाश्वइहागतः वसवः प्रदीक्षित अष्टो दिवाससो यज्ञयाः अग्निच्च जातवेदाच्छेत्येते तम्रास्वास्त्राम्ररदाः ताम्रवर्णास्थदासिताः दण्डहस्ताः क्वादग्धतः इतो रुद्राः परङ्गताः उक्तस्थानं प्रमाणञ्च पुरयुत बृहस्पतिच्छ सविता च विश्वरूपेण रूपैरिहागतं रथो नोदकवर्त्मना अप्सुषा इति दद्वयोः उक्तवेषो वासासि च कालवयवानहमितः प्रतीज्य वासाच्च इत्यस्मिनोः को अन्तरिक्षे शब्दं करोतीति वासिष्ठोरोहिणो मीमांसाञ्चक्रे तस्मै शा भवति वास्रेव विद्युते ब्राह्मणबुधर्णमसि ब्राह्मणबुधीर्णमसि ब्राह्मण अस्तर्णमसि ब्राह्मण उपस्तर्णमसि अवक्रामतः गर्भिण्यः अष्टपुप्रात् अष्टपत्नीमिमान् महीम् अहं वेदनामे मृत्युः न चा मृत्युः रघुहरात् अष्टयोन्यष्टपुत्रम् अष्टपदिधदमन्तरिक्षम् अहं वेदनेमे मृत्युः न च मृत्यो रघुर्हरत् अष्टयोनिमष्टपुत्राम् अष्टपत्नीम् ममोन्धैवम् अहं वेदना मृत्युः न च मृत्यो रघुहरत् सुत्रामाणं महीर्मूषुः अदित्यन्तरिक्षम् आदित्यर्मिताः सा पिता सा पुत्रः विश्वे देवादितिः पञ्चजनाः अदितिर्जातमदिति जनित्वम् अष्टो पुत्रासो अदितेः ये जातस्तन्वा परिदेवम् उपप्रेत्सप्तभिः परामार्ताण्डमास्यतु सप्तभिः पुत्रेन्दितिः उपप्रैतूर्यं त्वं युगायं प्रजायै मृत्यवे तत् परामार्ताण्डमा भरदिति तानमक्रमिष्यामः मित्रच्च वरुणच्च धाताचार्यमा च असच्च भगच्च इन्द्रच्च विभास्वाच्छेत्येते हिरण्यगर्भो हसस्सुच्छिषित ब्रह्मजज्ञानं तदित्पदहामिति गर्भप्रजापत्यः अतः पुरुषः सप्तपुरुषः यदास्थानं गर्भिण्यः योऽसौः तपन्नुदेते सा सर्वेषां भूतानां प्राणानादायोदेते मापे प्रजा मा पशूनां मा मम प्राणानादो योदगाः असो योस्तमेति सा सर्वेषां भूतानां प्राणानादायस्तमेति मा मे प्रजया मा पशूनां मा मम प्राणादय स्तङ्गाः असो या अपूर्वति सा सर्वेषां भूतानां प्राणैरापूर्यते मा मे प्रजा मा पशूनां मा मम प्राणैरापूरिष्टः असो यो पक्षीयते सा सर्वेषां भूतानां प्राणैरपक्षीयते मा मे प्रजा मा पशूनां मा मम प्राणैर्पक्षेष्ठाः अमोने नक्षत्राणि सर्वेषां भूतानां प्राणैरप प्रसर्पन्ति च मा मे प्रजाया मा पशूनां मा मम प्राणैरप प्रसृपत मोस्पृशपत इमे मासाच्छ सर्वेषां भूतानां प्राणैरप प्रसर्पन्ते स्वसर्पन्ते च मा मे प्रजया मा पशूनां मा मम प्राणैरप प्रसृपत मोत्सप्रत इम ऋतवः सर्वेषां भूतानां प्राणैरप
सर्पन्ति चोत्सर्पन्ति च मामे प्रजया मा पशूनां मा मम प्राणैरप प्रस्रपत मोत्सपत आयः संवत्सरः सर्वेषां भूतानां प्राणैरप प्रसर्पन्ति चोत्सर्पति च मामे प्रजया मा पशूनां मा मम प्राणैरप प्रस्रपः मोत्सप इदमः सर्वेषाः भूतानां मा मम प्राणैरप प्रसर्पन्ति सर्पते चोत्सर्पति च मामे प्रजया मा पशूनां मा मम प्राणैरप प्रस्रपः मोत्सपः ये रात्रिः सर्वेषां भूतानां प्राणैरप प्रसर्पति चोत्सर्पति च मामे प्रजया मा पशूनां मा मम प्राणैरप प्रस्रपः मोत्सपः ओं भूर्भुवस्सुवः एताध्वोमिदुनं मानो मिदिन् अधादिस्य स्याष्टपुरुषस्य वसूनामादित्यानस्थाने स्वतेजसा भाने रुद्राणामादित्यानस्थाने स्वतेजसा भाने आदित्यानामादित्यानस्थाने स्वतेजसा भाने सता सत्यानाम् आदित्यानस्तने स्वतेजसा भाने अभिद्वन्वत्तामभिघ्नतां वातवतां मरुताम् आदित्यान आध्याने स्वतेजसा भाने भुवनामादित्यानस्थाने स्वतेजसा भाने विश्वेशान्धेन वानम् आदित्यानस्थाने स्वतेजसा भाने संवत्सरस्य सवितुः आदित्यरस्य तेजसा भाने ओं भूर्भुवस्सुवः रश्मयोः ओं मिथुनं मानो मिथुनं दृढ्वयम् आरोगस्य स्थाने स्वतेजसा भाने भ्राजस्य स्थाने स्वतेजसा भाने पटरस्य स्थाने स्वतेजसा भाने पतंगस्य स्थाने स्वतेजसा भाने स्वर्णरस्य स्थाने स्वतेजसा भाने ज्योतिषे मतस्य स्थाने स्वतेजसा भाने विभासस्य स्थाने स्वतेजसा भाने कश्यपस्य स्थाने स्वतेजसा भाने ओं भूर्भुवस्सुवः ओं भूर्भुवस्सुवः आपो वो मिथुनं मानो मिथुनं रीढ्वम् अथ वयो रेकादश पुरुषस्येकादश स्त्रीकस्य प्रभ्राजमानाना रुद्राणस्थाने स्वतेजसा भाने व्यवधाताना रुद्राणस्थाने स्वतेजसा भाने वासिके वैजिताना रुद्राणस्थाने स्वतेजसा भाने रजताना रुद्राणस्थाने स्वतेजसा भाने परुषाणा रुद्राणस्थाने स्वतेजसा भाने श्यामाना रुद्राणस्थाने स्वतेजसा भाने कपिलान रुद्राणस्थाने स्वतेजसा भाने अतिलोहितान रुद्राणस्थाने स्वतेजसा भाने ऊर्ध्वाना रुद्राणां स्थाने स्वतेजसा भाने अवपतन्तानाः रुद्राणस्थाने स्वतेजसा भाने वैद्युताना रुद्राणस्थाने स्वतेजसा भाने प्रभ्राजमानीना रुद्राणीना स्थाने स्वतेजसा भाने व्यवधातीना रुद्राणीना स्थाने स्वतेजसा भाने वासिके वैद्युतेना रुद्राणीना स्थाने स्वतेजसा भाने रजतान रुद्राणीना स्थाने स्वतेजसा भाने परुषाणा रुद्राणीना स्थाने स्वतेजसा भाने श्यामाना रुद्राणीना स्थाने स्वतेजसा भाने कपिलान रुद्राणीना स्थाने स्वतेजसा भाने अतिलोहितेन रुद्राणीना स्थाने स्वतेजसा भाने ऊर्ध्वाना रुद्राणीना स्थाने स्वतेजसा भाने अवपतन्तेन रुद्राणीना स्थाने स्वतेजसा भाने वैद्युतेन रुद्राणीना स्थाने स्वतेजसा भाने ओं भूर्भुवस्सुवः रूपाणि वो मिथुनं मानो मिथुनं रीढ्वम् अदाग्नेरष्टपुरुषस्य अग्नेः पूर्वादिश्यस्य स्थाने स्वतेजसा भाने ज्ञातवेदस उपदिश्यस्य स्थाने स्वतेजसा भाने सहोजसो दक्षिणदिशस्य स्थाने स्वतेजसा भाने अजरा प्रभा उपदिश्यस्य स्थाने स्वतेजसा भाने वैश्वानरस्य
परदिश्यस्य स्थाने स्वतेजसा भानि नर्यापस उपदिश्यस्य स्थाने स्वतेजसा भानि पंक्तिराधसो दग्धिष्यस्य स्थाने स्वतेजसा भानि विसर्पण उपदिश्यस्य स्थाने स्वतेजसा भानि विसर्पण उपदिश्यस्य स्थाने स्वतेजसा भानि ओं भूर्भुवस्सुवः रूपाणि वो मिथुनं मानो मिथुनर्वीढ्वं दक्षिणपूर्वस्यां दिशि विसर्पे नरकः तस्मान्नः परिपाहि दक्षिणापरस्यां दिश्या विसर्पे नरकः तस्मान्नः परिपाहि उत्तरपरस्यां दिशि विषादी नरकः तस्मान्नः परिपाहि उत्तरपरस्यां दिश्या विषादी नरकः तस्मान्नः परिपाहि आयस्मिन् सप्त वासवा इन्द्रियाणि शतकृतविच्येते इन्द्रघोषावो वसुभिः पुरस्ताधुपदिता तथा दतां मनोजवसो वः पितृव्यदक्षिण अत उपदधातां प्रचेतवारो रुद्रैः पश्चादुपदधाततम् विश्वकर्मा वादित्यरुत्तरत उपदधातां त्वष्टावो रूपैरूपपरिष्टा पदददातां संघानं वा पच्छादिते आदित्यः सर्वोऽग्ने पृथिव्यां वायुरन्तरिक्षो वृक्षे सूर्यो दिवि चन्द्रमा दिक्षु नक्षत्राणि स्वलोके एवा ह्यग्ने एवा हि वायो एवा हीन्द्र एवा हि पूषान् एवा हि देवाः आपमापामपस्सर्वाः अस्मादस्मादितो मतः अग्निर्वायुच्च सूर्यच्च सह सञ्चस्करद्धिया वायुवस्व रश्मिपतयः मरीच्यात्मावो बभ्रुव देवीर्भुवनसुवर्हि पुत्रवत्वाय मे मतः महन्नाम्नीर्महामानः महासो महासत्त्वाः देवीः पर्जन्यसूपरि पुत्रपत्वाय मे सुत आपासृष्टिमपारक्षः आपास्नुष्टे मापारघम् अपाघ्रोमपच वर्तिम् अपदेवीरितो हित वज्रं देवीरजिताच्छ बोनं देवसूवरिः आजित्या नदीतिं देवीं योनिनोर्ध्वमुदीशत भद्रं कर्णेभिः शृणीयाम देवाः भद्रं पश्यमाक्षभिर्यजत्राः श्रीरग्नैरङ्गैष्टिष्ट्वागं स्वस्तनूभिः व्यसेम देवहितं युधायुः स्वस्तिन इन्द्रो वृद्रश्रवः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्योरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु केतवारुणाच्छवृषयो वातरसनाः प्रतिष्ठास्य ददाहि समाहितासो सहस्रधायसं शिवानस्यन्तं भवन्तो दिव्यापवोषधयः सुम्रीडीका सरस्वते माते व्योमसन्द्रसिदे व्योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवते चन्द्रमा आपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवते या एवं वेद योपामायतनं वेद आयतवान् भवते अग्निर्वा आपामायतनम् आयतनवान् भवते योऽग्नेरायतनं वेद आयतनवान् भवते आपोहराग्ने आपोभ अग्नेरायतनम् आयतनवान् भवते या एवं वेद योपामायतनं वेद आयतनं वान् भवते वायुर्वा आपामायतनम् आयतनवान् भवते यो हयरोयनतनं वेद आयतनवान् भवते आपो वै वायुरोयतनम् आयतनवान् भवते या एवं वेद योपामायतनं वेद आयतनवान् भवते असो वै तपन्नपामायतनम् आयतनवान् भवते योमस्यः तपतायतनं वेद आयतनवान् भवते आपो भावः आमुष्य तपतायतनम् आयतनवान् भवते या एवं वेद योपामायतनं वेद आयतनवान् भवते चन्द्रमा आपामायतनम् आयतनवान् भवते चन्द्रमसा आयतनं वेद आयतनवान् भवते आपो वै चन्द्रमसा आयतनम् आयतनवान् भवते या एवं वेद
मायतनं वेद आयतनवान् भवति नक्षत्राणि वा आपामायतनम् आयतनवान् भवति यो नक्षत्राणमायतनम् आयतनवान् भवति या एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा आपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्य आयतनम् आयतनवान् भवति या एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा आपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति या एवं वेद योप्सुनावं प्रतिष्ठितां वेद प्रत्ययशा तिष्ठते इमे वै लोका अप्सु प्रतिष्ठिताः तदेशाभ्यानोक्त अपारसमुदयः सन् सूर्ये शुक्रसमाभृतम् अपारसस्य यो रसः तं वो गृह्णाम्युत्तममिति इमे वै लोका अपारसः ते मुष्मीन्नजित्ये समाभृताः जनुदग्ने मुत्तरभेदिङ्कात्वा आपां पूरयित्वा गुल्फदग्धं पुष्करपर्णैः पुष्करदण्डैः पुष्करैः च सस्तीर्य तस्मिन् विहायसे अग्निं प्रणीयो उपमसमाधाय ब्रह्मवाजिनो वदन्ते कस्मात् प्रणीते यमग्निच्छीयते सा प्रणीते यमप्सुह्यूयं चीयते असो भुवनेऽप्यानाहिताग्निरेताः तमभिताहेता एता अभीष्टका उपदधाति अग्निहोत्रे दस्य पूर्णमासयोः पशुबन्धे चातुर्मास्येषु अधो आहुः सर्वेषु यज्ञकृतुष्यते एतद्धस्मवा आहुस्यण्डिलाः कमग्निञ्चिनुते सत्रियमग्निं चिन्वानाः संवत्सरं प्रत्यक्षेण कमग्निञ्चितनुते सावित्रिमग्निं चिन्वानः आमुमादित्यं प्रत्यक्षेण कमग्निं चिनुते नाचिकेतमग्निं चन्वानाः प्राणान् प्रत्यक्षेण कमग्निं चिनुते चातुहोत्रियमग्निं चन्वानः ब्रह्म प्रत्यक्षेण कमग्निं चिनुते वैश्वस्य जनग्निं चिन्वानः शरीरं प्रत्यक्षेण कमग्निं चिनुते उपमानुमावाक्यमासु मग्निं चिन्वानः ईमान् लोकान् प्रत्यक्षेण कमग्निं चिनुते इममारुणकेतो कमग्निं चिन्वानः या योवास सीताच्छमुताच्छ व्यतापतितमिति योग्नैर्मेधूय वेदमिथुनावान् भवति आपो व अग्नेर्मध्रूयः मिथुनावान् भवति या एवं वेद आपो वा इदमानश्चलीलमेव स प्रजापतिरेकः पुष्करपर्णे समभवत् तस्मान्तरन्मानन् कामः समवर्तत इदं सृजेयमित तस्माज्जुतिर्पुरुषो मनमसभिः गच्छति तद्वाचा वदति तत्कर्मणा करोति तदशाभ्यो नाक्ता कामस्तदग्रे समवर्तताधि मनसो रेतः प्रथमं यथासीतो सतो बन्धुमसते निर्विन्धन् हृदि प्रतीश्यो कवयो मनीषेति उपैनन्त दुपनमते यत्कामो भवति यावं वेद सा तपो तपस्तप्यत तपस्तप्य शरीरमधुनत नुत तस्य यन्मानसमानसीतो ततोरुणाः केतवावातरशान ऋषयवधतिष्ठन् यो नखाः ते वैखानसाः ये वालाः ते वालकिलाः यो रसः सोपामाम् अन्तर्गतः कूर्मं भूतसर्पं तमब्रवीत् मम वै त्वद्भास समभूत् नेत्रभवेत् पूर्वमेवाहमिहासनिते तत्पुरुषस्य पुरुषत्वं सा सहस्रशीर्षा पुरुषः सहस्राक्षस सहस्रभात् भूत्वा दतिष्ठत्
तमब्रवीत् त्वं वै समभूः त्वमिदं पूर्वः कुरिष्येते सायत आदायापः अंजलीना पुरस्तादुपाधदात् एवाशेवेते तथा आदित्यवदतिष्ठत् सा प्राचीधिक अधारुणः केतुर्दक्षिणता उपाधदात् ये व्याघ्ना इति ततो वा अग्निरुधतिष्ठत् सा दक्षिणाधिक अधारुणः केतुः पश्चादुपददात् एवाहि वायो इति ततो वायुरुधितिष्ठत् सा प्रतीचेदिके दिक् अदारुणः केतुरुत्तरतः उपाधादात् एवाहिन्द्रेति ततो वा इन्द्र उदतिष्ठत् सोधीचिदिक् अधारुणः केतुर्मध्य उपाधदात् एवाहि पूषन्निते ततो वै पूषोधतिष्ठत् सेयं दिक् अदारुणः केतुर्परिष्ठाधु पाधदात् एवाहि देवाहि दहते ततो देवमनुष्याः पितरः गन्धर्वाप्सरसोच्छ दत्तिष्ठन् सोर्धादिको या विप्रशो विपरापत्तन् ताभ्योऽसुरा रक्षसी पिशाचाच्छो दतिष्ठन् तस्मात् ते पराभवन् विपृढ्यो हिते समभवन् तदेशाभ्यान्नोक्ता आपूह यद्ब्रह्म तीर्घर्म मायन् दक्षं ददान जनयन्ति संयम्भुं तथा इमेध्यसृजन्त सर्गाः अद्भ्यो वा यदं समभूत् तस्माद्धिदा सर्वं शिथिलमिवाद्रवमिवाभवत् प्रजापतिरावतत् आत्मनात्मानं विधाय तदेवानुप्राविशत् तदेशाभ्यानोक्त विधाय लोकान् विधाय भूतानि विधाय सर्वाः प्रदिशोदिशच्छ प्रजापतिः प्रथमाझ ऋतस्यात्मानात्मानभिः संविवेश्यते शेते सर्वमे वेदमास्त्वा सर्वमवरुद्धय तदेवानुमः प्रविशते या एवं वेद चतुष्टया आपो गृह्णति चत्वारि वा आपारूपाणि मेधो विद्युत् स्तनयत्नुर्वृष्ण्युः तान्येवावरुन्धे अतपतिवर्ष्या गृह्णाति ताः पुरस्तादुपदः ददाति एता वै ब्रह्मवर्चस्य आपः मुखतः एव ब्रह्मवर्चः समरुन्धे तस्मान्मुखतो ब्रह्मवर्चस्य सितरः कूप्या गृह्णाति ता दक्षिणता उपदधाति एता वै तेजस्विनी नीरापः तेज वा एवास्य दक्षिणतो दधाति तस्माद्दक्षिणो अर्धतेजस्वी तरः स्थावरा गृह्णाति ता पश्चा द्विपदा दधाति प्रतिष्ठिता वै स्थावराः पश्चादेव प्रतिष्ठते वहां तीर्घ्रहत्नीति तावत्तरता उपदधाति ओजसा वायेत वहन्तीरोवोद्धरतीरव आकुजतीरव धावन्ति ओजा एवास्योत्तरतो दधाति तस्माद्धुत्वोर्ध ओजस्वीतरः संभार्या गृह्णाति तामध्य उपदधाति इयं वै संभार्याः अस्यामेव प्रतिष्ठते पल्वल्या गृह्णीति गृह्णाति ता उपरिष्टा दुपदः ददाति असो वै पल्वयाः अमुष्यामेव प्रतिष्ठते दिक्षुपदधाति दिक्षु वा आपः अन्नं वा आपः अद्वोचा च अन्नं जायते यदवध्योन्नं जायते तदवरुन्धे तं वा एता वरुणाः केतव वातरसाना ऋषियो चिन्वन् तस्मादारुणकेतकः तदेशाभ्यानोक्त केतवा अरुणा सच्छ ऋषयो वातरसनाः प्रतिष्ठा शतादाहि समाहितासो सहस्रधाय समिते शतसच्छैव सहस्रश्च प्रतिष्ठते या एतमग्निं चिनुते या उचैनमेवं वेद यानुदग्नेः मुत्तरवेधिं कात्वा आपाम्बूरयते आपः सर्वत्वाय पुष्कर पर्णरुक्मं पुरुषमित्युपदधाति तपो वै पुष्करपर्णं
एव देवास्ते तदवरुन्धे कूर्मप ददाति आपामेव मेधमवरुण्ढे अधो स्वर्गस्लोकन्यसमष्टैः अपमापाम सस्यार्वा आस्मादस्मादितो मतः अग्निर्वायुच्छा सहसं च स्करर्धिया इति वायुवस्व रश्मिपतयः लोकं प्रणिच्छिद्रं प्रणः यास्तिस्राः परमजाः इन्द्रघोषावो वसुभिरे वाह्ये वेते पञ्चचितया उपददाति पाञ्चोऽग्निः यावनेवाग्निः सन्तञ्च्युनते लोकं प्रणया द्वितीया मुपददाति पञ्चपदा वै विराटो तस्या वायियं पादः अप्नरिक्षं पादः द्योः पादः दिशापादः परोरजाः पादः विराज्यैव प्रतितिष्ठते या एतमग्निञ्चुनते या उचैनमिवं वेद अग्निं प्रणीयोप समादाय तमभित एताभीष्टक उपदधाति अग्निहोत्रे दर्श पूर्णमासयोः वसुबन्धे च तुर्मास्येषु अदोह आहुः सर्वेषु यज्ञकृतिष्यते अतः स्माहारुण्यस्वायम्भुवः सावित्रः सर्वोऽग्निर्त्यननुषङ्गं मन्यामहे नाना वा एतासां वीर्याणि कमग्निञ्चुनते सत्रियमग्निं चिवानः कमिग्निञ्चुनुते सावित्रमग्निं चिवानः कमिग्निञ्चुनते वनाचिकेतमग्निं चिवानः कमिग्निञ्चुनते चातुर्होत्रियमग्निं चिवानः कमिग्निञ्चुनते वैश्वसृजमग्निं चिवानः कमग्निञ्चुनते उपानुवाक्यामाशुमग्निं चिवानः कमग्निञ्चुनते इममारुणकेन्तङ्गमग्निं चिवानः इति वाग्निः व्रपाणो संस्वलायेत तान्येतास्य यज्ञः तस्मान्यान्मनुष्य सोत्तरवेदेषु कृतिषु चीन्वित उत्तरवेद्याग्नि इच्छीयते प्रजाकामच्छिन्वित प्रजापत्यो वा एषाग्नि प्रजापत्यः प्रजावान् भवति या एवं वेद पशुकामच्छिन्वित संघ्नानं यवा एतत् पशूनां यदापः पशूनामेव संघ्नानेऽग्निञ्चिनुते पशुमान् भवति या एवं वेद पृष्टिकामच्छिन्वित आपो वै वृष्टिः पर्जन्यो वर्षको भवति या एवं वेद अमायावै चिन्वित आपो वै भेषजमेवास्मै करोति सर्वमायुरेति अभिचरच्छिन्वित ओज्रो वै आपः ओज्रमेव भ्रातृव्यभ्यः प्रहरति स्तुणत एनं तेजस्कामो यशस्कामः ब्रह्मवर्चसा कामः स्वर्गमाकामच्छनीन्वित एतवद्वा वास्ति यावदेवास्ति तदवरं धे तस्मै तदो व्रतं वर्षति न धावेत् अमृतं वा आपः अमृत्स्यानन्तरित्यै नाप्सु मूत्रपुरीं कुर्यात् न विष्टिनिष्ठिवेत् न विवसनस्सनस्नायात् गुह्यो वा योषाग्निः एतस्याग्नेरसरनभाभ्यारोहयान कूर्मस्य स्नियात् नोदकस्याघातुकान्येन मोदकानि भवन्ति अघूतकापः या एतमग्निञ्चुनुते या उचैनमवं वेद इमानुकं भुवन शेषधेम इन्द्रश्च विश्वचे देवाः यज्ञश्च सन्तन्वञ्च प्रजान्धा आदित्यरैन्द्रस्य मा शेष धातु आदित्यैरिन्द्रः सगणो मरुद्भिः अस्माकं भूत्वा वितातनूनाम् आप्लवस्य प्रप्लवस्य अंढिभवज मामहुः सुखादीन्धु दुःखनिधनां प्रतिमुञ्चस्व स्वांपुरं परीच्य स्वायम्भुवः ये शरीराण्यकल्पयन् ते देहं कल्पयन्तु मा च ते क्यास्मातीरिषतो उत्तिष्ठता मा स्वप्तताग्निविच्छन्धुत भारत राज्ञः सोमस्य तृप्तासः सूर्येण मसैजोषाशसा सुवासाः अष्टाचक्रनवद्वारा देवानां भोरयोध्य तस्मा हिरण्मयः कोशः
स्वर्गो लोको ज्योतिषाश्रितः यो वैतां ब्राह्मणो वेद अमृतेन मृतां पुरीं तस्मै ब्रह्मा च आयुः कीर्तिं प्रजां ददुः विभ्राजमानाः हरिणीं यशसा संपरिवृतां पुरहिरण्या या ब्रह्म विवसेन पराजिता पराङ्गेच्चञ्झ्यामया पराङ्गेच्चनाशके यजामत्रच्चान्वेते विद्वान् देवासुरानुभयान् यत्कुमारीमन्ध्रयते यद्योषध्यस्त्व तीव्रत अरिष्टं यत्किञ्च क्रियते अग्निस्तदनुवेदते अश्रुतास्फुताश्रतच्च यज्ञानो पियजस्वज्वनः स्वस्वर्धन्तो नापेक्षन्ते इन्द्रमग्निच्छ यो विदुः सिकतायवं संयन्ते रश्मिभिः सह मुदीरिताः अस्माल्लोकाधा मुष्माच्छ ऋषिभिर्दात्मस्भिः आपेतानेतविच सर्वतातः ये त्रस्ता पुराणा ये च नूतानः अहोभिरद्भिरक्तुभिव्यक्तं यमो ददात्वापानं स्मरेण मुनन्तु नृपात्वराः अकृष्टाया च कृष्णजाः कुमारीषु कनीनिषु जारिणीषु चाये हिताः रेतः पीताण्डपीताः अङ्गारेषु च